ఓం నమో వెంకటేశాయ. భగవంతుణ్ణి పొందడానికి 9 విధములైనటువంటి భక్తి మార్గములు ఉన్నాయి అని, వాటిల్లో శ్రవణము అనేటటువంటి భక్తి మార్గం మొదటగా చెప్పబడింది. ఇటువంటి భక్తి మార్గాన్ని అవలంబించి తరించినటువంటి పరమ భాగవతోత్తముడైనటువంటి పరీక్షన్ మహారాజు యొక్క వృత్తాంతాన్ని మనం సంక్షేపంగా తెలుసుకుని ఉన్నాము. ఇక ఆ వరసలో రెండవ భక్తి మార్గంగా చెప్పబడినటువంటిది కీర్తనం. అంటే భగవన్నామాన్ని నిరంతరం కీర్తిస్తూ ఉండడం, లేదా భగవత్ స్తోత్రములను పారాయణం చేస్తూ ఉండడం, అదేవిధంగా భగవంతుడి యొక్క స్వరూపాన్ని తెలిపేటటువంటి మంత్రములతోటి నిరంతరం ఆయన్ని కీర్తిస్తూ ఉండడం. ఇటువంటి కీర్తనము అనేటటువంటి భక్తి మార్గాన్ని అవలంబించి తరించిన వారిలో ముఖ్యుడిగా మనం చెప్పుకోవలసింది శ్రీ శుకయోగీంద్రుల వారు. ఈయన వ్యాసమహర్షి యొక్క కుమారుడు. వ్యాసమహర్షి సంతానార్థి అయి పరమాత్మను గురించి తపస్సు చేస్తే ఆ పరమాత్మ సంతోషించి ప్రసాదించినటువంటి పుత్రుడే ఈ శుకమహర్షి. ఇతడు వ్యాసుడు కంటే కూడా కొన్ని వైరాగ్యంలో చాలా గొప్పవాడు అని చెప్పడంలో అతిశయోక్తి లేదు. మహాజ్ఞాని, గొప్ప విద్వాంసుడు, అంచేత సకల గుణ సంపన్నుడైనటువంటి ఈ శుకయోగేంద్రుల వారు ఈ కీర్తనము అనేటటువంటి భక్తి మార్గం ద్వారా ఎలా తరించారు అని అంటే, ఈ శుకయోగేంద్రుల జన్మ చాలా విచిత్రంగా ఉంటుంది. ఈయనకి సగభాగం చిలుక ఆకారము, మిగిలిన భాగం మనుష్యుని యొక్క ఆకృతి. ఇలాగా చిలుక ఆకృతిని పొందడానికి ఘృతాచి అనేటటువంటి ఒక అప్సరస కారణంగా మనకి పురాణాలు తెలియజేస్తూ ఉన్నాయి. ఈ స్వరూపంలో ఒక ఔచిత్యాన్ని కూడా మనం గ్రహించాలి. సాధారణంగా చిలుక మాట్లాడుతూ ఉంటే చాలా ఆహ్లాదకరంగా ఉంటుంది, మళ్ళీ మళ్ళీ వినాలి అనేటటువంటి కోరికని కలుగజేస్తుంది. అటువంటి శుకయోగీంద్రులు భాగవతం చెబుతూ ఉంటే పరీక్షన్ మహారాజుకి ఆయన ఎంతో శ్రద్ధతోటి వినే విధంగా ఈయన యొక్క ప్రవచనం సాగింది. కనుక అటువంటి చిలుక ఆకారాన్ని పొందడంలో ఈ విధమైనటువంటి ఔచిత్యాన్ని కూడా మనం చెప్పుకోవచ్చు. ఇక ఈయన ఆత్మజ్ఞానాన్ని పొందడం కోసం జనక మహారాజు దగ్గరికి పంపించబడతాడు వ్యాసుడైనటువంటి తండ్రి అయినటువంటి వ్యాస మహర్షి చేత. అక్కడ ఆత్మజ్ఞానాన్ని పొంది పరిపూర్ణమైనటువంటి వైరాగ్యాన్ని అనుభవించి ఇక బ్రహ్మలోకానికి ప్రయాణం చేస్తూ ఉంటే మధ్యలో ఈ పరీక్షన్ మహారాజు తారసపడ్డం, అతని యొక్క వృత్తాంతాన్ని తెలుసుకోవడం, అతన్ని తరింపజేయడం కోసం భగవత్ కథారూపమైనటువంటి భాగవతాన్ని ఆయనకి వినిపించడం చేశారు. ఈ విధంగా భగవత్ కథా శ్రవణం చేయించడం ద్వారా పరీక్షన్ మహారాజుని తరింపజేసి తను స్వయంగా ఆ భగవత్ కథలను కీర్తించడం ద్వారా తరించారు. అంచేతనే మహాత్ముల లక్షణం చెబుతూ స్వయం తీర్త్వా పరాంస్తారయతి అంటారు. ముందర మనం తరించాలి, తర్వాత ఎదుటివాడిని తరింపజేయాలి. అంతేగాని ఉచిత సలహా చెప్పి ఎదురువాడికి చెప్పకూడదు. కనుకనే ఈయన మహాత్ముడయ్యాడు. ఇంతే కాకుండా ఈ విధంగా భక్తి మార్గంలో తరించినటువంటి అనేక మంది మహానుభావులు మనకి కనిపిస్తూనే ఉన్నారు. దానిలో శ్రీవారి మీద అనేక కృతులను రచించి స్వరపరిచి వాటి ద్వారా కీర్తిస్తూ శ్రీవారి యొక్క అనుగ్రహాన్ని పరిపూర్ణంగా పొందినటువంటి తాళ్లపాక అన్నమాచార్యులు కూడా ప్రధానుడు. అదేవిధంగా భక్త రామదాసు, త్యాగరాజస్వామి, అలాగే మీరాబాయి మొదలైన వాళ్ళందరూ కూడా ఈ కీర్తనం అనేటువంటి భక్తి మార్గాన్ని అవలంబించి స్వామి యొక్క పరిపూర్ణమైనటువంటి అనుగ్రహాన్ని పొందారు. ఇక ఈయన యొక్క మరో గొప్ప విశేషం ఏమిటంటే శ్రీ శుక్ల వారి యొక్క లోకంలో పరాజయాన్ని ఎవరూ కోరుకోరు. కానీ రెండు విషయాల్లో పరాజయాన్ని కోరుకోమని చెబుతూ ఉంది శాస్త్రం. ఎందుకు కోరుకోమందంటే అటువంటి పరాజయం కూడా మనకు ఆనందాన్ని ఇస్తుంది కనుక. అది ఒకటి పుత్రాజిచ్ఛేత్ పరాజయం, రెండవది శిష్యాదిచ్ఛేత్ పరాజయం అని చెప్పి. పుత్రుడు తన తండ్రి కంటే గొప్పవాడైతే దానివల్ల పొందినటువంటి పరాజయం ఈ తండ్రికి ఆనందాన్ని ఇస్తుంది. అదేవిధంగా శిష్యుడు తనకంటే కూడా అధికమైనటువంటి విద్యను సంపాదిస్తే అది కూడా గురువుకి ఆనందహేతు అవుతుంది. ఈ విధమైనటువంటి పుత్రాజిచ్చేత్ పరాజయం అనేటటువంటి వాక్యానికి ఉదాహరణభూతంగా నిలబడినటువంటి శ్రీ శుకయోగేంద్రుల వారిని చూసి తన తండ్రి అయినటువంటి వ్యాస మహర్షి మిక్కిలి ఆనందానికి గురవుతాడు. ఇక మనం ప్రధానంగా చెప్పుకోవాల్సింది, వీరందరూ కూడా అతి తేలికైనటువంటి ఈ కీర్తనం అనేటటువంటి భక్తి మార్గం ద్వారా ధరించారు. కనుక మనందరం కూడా నిరంతరం స్వామివారి యొక్క నామాన్ని సంకీర్తనం చేయడం లేదా ఆయన స్తోత్రములను నిరంతరం పఠించడం మొదలైనటువంటి కార్యక్రమముల ద్వారా కీర్తనం అనే భక్తి మార్గంలో ప్రయాణిస్తూ స్వామివారి యొక్క పరిపూర్ణమైన అనుగ్రహానికి పాత్రులవుదాం అని తెలియజేస్తూ ఈనాటి వేదపారాయణాన్ని మొదలు పెడుతున్నాం. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. యవత్వం యద్యద్యవత్వం యవత్వం యత్ యద్వైకం కథం వైకం కథం యద్యద్వైకం కథం వైకంకతం మంథి పాత్రం వైకంకతం వైకంకతం మంథి పాత్రం మంథి పాత్రం భవతి భవతి మంథి పాత్రం మంథి పాత్రం భవతి పాత్రమితి మంథి పాత్రం భవతి సక్తుభిः సక్తుభిర్భవతి భవతి సక్తుభిः శ్రీణాతి శ్రీణాతి సక్తుభిः సక్తుభిः శ్రీణాతి సక్తుభిరితి సక్తుభిः శ్రీణాతి ప్రజాపతేః ప్రజాపతేः శ్రీణాతి శ్రీణాతి ప్రజాపతేः ప్రజాపతేరేవైవ ప్రజాపతేః ప్రజాపతేరేవ ప్రజాపతేరితి ప్రజాపతేः ఏవ తత్తదేవైవ తత్ చక్షుశ్చక్షుస్తత్తచ్చక్షుః చక్షుः సగం సంచక్షుశ్చక్షుः సం సంభరతి భరతి సగం సంభరతి భరతి బ్రహ్మవాదినో బ్రహ్మవాదినో భరతి భరతి బ్రహ్మవాదినः బ్రహ్మవాదినో పతంతి పతంతి బ్రహ్మవాదినో బ్రహ్మవాదినో పతంతి బ్రహ్మవాదిన ఇతి బ్రహ్మవాదినः పతంతి కస్మాత్ కస్మాత్ పతంతి పతంతి కస్మాత్ కస్మాత్ సత్యాత్ సత్యాత్ కస్మాత్ కస్మాత్ సత్యాత్ సత్యాన్ బంధి పాత్రం బంధి పాత్రకం సత్యాత్ సత్యాన్ బంధి పాత్రం మంథి పాత్రకో సదः సదో మంథి పాత్రం మంథి పాత్రకో సదः మంథి పాత్రమితి మంథి పాత్రం సదో నన సదः సదో నాశ్నుతే శ్నుతే నాశ్నుతే నాశ్నుత ఇతీత్యశ్నుతే శ్నుత ఇతి ఆర్తపాత్రమా ఆర్తపాత్రమితీత్యా ఆర్తపాత్రం ఆర్తపాత్రకో హిహ్యార్తపాత్రమార్తపాత్రకో హి ఆర్తపాత్రమిత్యా ఆర్తపాత్రం హీతీతి హీతి ఇతి బ్రూయాత్ బ్రూయాదితీతి బ్రూయాత్ బ్రూయాద్యద్యద్ బ్రూయాద్ బ్రూయాద్యత్ యతశ్ను వీతాశ్చు వీత యద్యతశ్ను వీతా వీతాంధోంధోష్ణువీతాష్ణువీతాంధः ధ్వర్యురధ్వర్యురంధోంధోధ్వర్యుః ధ్వర్యుः స్యాత్ స్యాదధ్వర్యురధ్వర్యుः స్యాత్ స్యాదార్తిమార్తిగ్గు స్యాత్ స్యాదార్తిం ఆర్తిమార్తిమార్తిమా ఛేదృచ్ఛేదార్ఛేత్ ఛేత్తస్మాత్ తస్మాదృచ్ఛేదృచ్ఛేత్ తస్మాత్ తస్మాన్నన తస్మాత్ తస్మాన్నా నాశ్నుతే శ్నుతే నాశ్నుతే అశ్నుత ఇత్యశ్నుతే దేవా why why దేవా దేవా why why యద్యద్ why why యత్ యజ్ఞే యజ్ఞే యద్యద్యజ్ఞే యజ్ఞే కుర్వత కుర్వత యజ్ఞే యజ్ఞే కుర్వత కుర్వత తత్తద కుర్వత కుర్వత తత్ అసురా అసురాస్తత్తదసురాః అసురా కుర్వత కుర్వత అసురా అసురా కుర్వత కుర్వత తే తే కుర్వత కుర్వత తే తే దేవా దేవాస్తే తే దేవాః దేవా ఆగ్రయణాగ్రానాగ్రయణాగ్రాన్ దేవా దేవా ఆగ్రయణాగ్రాను ఆగ్రయణాగ్రాన్ గ్రహాన్ గ్రహానాగ్రయణాగ్రానాగ్రయణాగ్రాన్ గ్రహాన్ ఆగ్రయణాగ్రానిత్యా ఆగ్రయణా అగ్రాను గ్రహాన పశ్యన్న పశ్యన్ గ్రహాన్ గ్రహాన పశ్యన్ పశ్యంతాగుస్తాన పశ్యన్న పశ్యంతాన్ తాన గృహ్ణతా గృహ్ణత తాగుస్తాన గృహ్ణత గృహ్ణత తతస్తతో గృహ్ణత గృహ్ణత తతః తతో वै वै ततस्ततो वै वै ते ते वै वै ते ग्रमग्रन्ते तेऽग्रम् अग्रम् परि पर्यग्रमग्रम् परि पर्यायन्नायन् परिपर्यायन् आयनु यस्य यस्यायन्नायनु यस्य यस्यैवमेवं यस्य यस्यैवम् एवम् विदुषो विदुष एवमेवम् विदुषः विदुष आग्रयणाग्रा आग्रयणाग्रा विदुषो विदुष आग्रयणाग्राः आग्रयणाग्राग्रहाग्रह आग्रयणाग्रा आग्रयणाग्राग्रहाः आग्रयणाग्रा इत्याग्रयणाग्राः ग्रहा गृह्यन्ते गृह्यन्ते ग्रहा ग्रहा गृह्यन्ते गृह्यन्ते ग्रमग्रम् गृह्यन्ते गृह्यन्तेऽग्रम् अग्रमेवैवाग्रमग्रमेव एव समानानागो समानानामेवैव समानानाम् समानानाम् परि समानानागुं समानानाम् परि पर्येत्येति परिपर्येति रुग्णवत्या रुग्णवत्यैत्येति रुग्णवत्या रुग्णवत्यर्चर्चा रुग्णवत्या रुग्णवत्यर्चा रुग्णवत्येति रुग्णावत्या भ्रातृव्यवतो भ्रातृव्यवत ऋचर्चा भ्रातृव्यवतः भ्रातृव्यवतो गृह्णीयात् गृह्णीयात् भ्रातृव्यवतो भ्रातृव्यवतो गृह्णीयात् भ्रातृव्यवत इति भ्रातृव्यावतः गृह्णीयात् भ्रातृव्यस्य भ्रातृव्यस्य गृह्णीयात् गृह्णीयात् भ्रातृव्यस्य भ्रातृव्यस्यैवैव भ्रातृव्यस्य भ्रातृव्यस्यैव एव रुक्त्वा रुक्त्वैवैव रुक्त्वा रुक्त्वाग्रमग्रगो रुक्त्वा रुक्त्वाग्रम् अग्रगौ समानानागौ समानानामग्रमग्रगौ समानाना समानानाम् परि समानानागो समानानाम् परि पर्येत्येति परिपर्येति एति ये य एत्येति ये ये देवा देवा ये ये देवाः देवा दिवि दिवि देवा देवा दिवि एकादशैकादश दिवि दिव्येकादश एकादशस्थस्थैकादशैकादशस्थ स्थेतीति स्थस्थेति हेतीत्याह हैतावतीरेतावतीराः हैतावतीः एतावतीर्वै वा एतावतीरेतावतीर्वै वै देवता देवता वै वै देवताः देवतास्ताभ्यस्ताभ्यो देवता देवतास्ताभ्यः ताभ्य एवैव ताभ्यस्ताभ्य एव एवैनमेनमेवैवैनम् एनगुं सर्वाभ्यः सर्वाभ्य एनमेनगुं सर्वाभ्यः सर्वाभ्यो गृह्णाति गृह्णाति सर्वाभ्यः सर्वाभ्यो गृह्णाति गृह्णात्येष एष गृह्णाति गृह्णात्येषः एष ते त एष एष ते तेयो निर्योनिस्ते तेयोनिः यो निर्विश्वेभ्यो विश्वेभ्यो यो निर्यो निर्विश्वेभ्यः विश्वेभ्यस्त्वा त्वा विश्वेभ्यो विश्वेभ्यस्त्वा देवेभ्यो देवेभ्यस्त्वा त्वा देवेभ्यः देवेभ्य इतीति देवेभ्यो देवेभ्य इति इत्याह हेतीत्याह आह वैश्वदेवो वैश्वदेव आहाह वैश्वदेवः वैश्वदेवो हि हि वैश्वदेवो वैश्वदेवो हि वैश्वदेव इति वैश्वदेवः एष एष हि ह्येषः एष देवतया देवतयैष एष देवतया देवतया वाग्वाग्देवतया देवतया वाग् वाग् वै वै वाग् वाग् वै वै देवेभ्यो देवेभ्यो वै वै देवेभ्यः देवेभ्यो पाप देवेभ्यो देवेभ्यो पाप क्रामदक्रामदपापाक्रामद क्रामद्यज्ञाय यज्ञायाक्रामदक्रामद्यज्ञाय यज्ञायातिष्ठमानातिष्ठमाना यज्ञाय यज्ञायातिष्ठमाना तिष्ठमाना ते ते तिष्ठमाना तिष्ठमाना ते ते देवा देवास्ते ते देवाः देवा वाचि वाचि देवा देवा वाचि वाच्यपक्रान्तायामपक्रान्तायाम् वाचि वाच्यपक्रान्तायाम् अपक्रान्तायाम् तूष्णीम् तूष्णीमपक्रान्तायामपक्रान्तायाम् तूष्णीम् अपक्रान्तायामित्यपाक्रान्तायाम् तूष्णीम् ग्रहान् ग्रहान् तूष्णीम् तूष्णीम् ग्रहान् ग्रहान गृह्णता गृह्णत ग्रहान् ग्रहान गृह्णता गृह्णत सा सा गृह्णता गृह्णत सा सामन्यता मन्यत सा सामन्यता मन्यत वाग् वागमन्यता मन्यत वाग् वागन्तरन्तर्वाग्वागन्तः अन्तर्यन्ति यन्त्यन्तरन्तर्यन्ति यन्ति वै वै यन्ति यन्ति वै वै मा मा वै वै मा एतीति मामेति इति सा। सेतीति सा साग्रयणमाग्रयणगो सा साग्रयणम् आग्रयणम् प्रति प्रत्या आग्रयणमा आग्रयणम् प्रति प्रत्या प्रति प्रत्या आगच्छत गच्छदागच्छत् गच्छत्तत्तदगच्छदगच्छत्तत् तदा आग्रयणस्य तत्तदा आग्रयणस्य आग्रयणस्याग्रयणत्वमाग्रयणत्वमाग्रयणस्य आग्रयणस्याग्रयणत्वम् आग्रयणत्वम् तस्मात् तस्मादाग्रयणत्वमा आग्रयणत्वम् तस्मात् आग्रयणत्वमित्या आग्रयणात्वम् तस्मादाग्रयण आग्रयणे तस्मात् तस्मादाग्रयणे आग्रयणे वाग्वागाग्रयण आग्रयणे वाग् वाग्विवाग्वाग्वि विसृज्यते सृज्यते विसृज्यते सृज्यते यद्यत् सृज्यते सृज्यते यत् तूष्णीम् तूष्णीम् यद्यत्तूष्णीम् तूष्णीम् पूर्वे पूर्वे तूष्णीम् तूष्णीम् पूर्वे पूर्वे ग्रहा ग्रहाः पूर्वे पूर्वे ग्रहाः गृह्यन्ते गृह्यन्ते ग्रहा ग्रहा गृह्यन्ते गृह्यन्ते यथा यथा गृह्यन्ते गृह्यन्ते यथा आत्सारी सारी यथा यथा आत्सारी सारीयति यतित्सारीत्सारीयति यति मे म इयति यति मे आख आखो मे म आखः आख इयति यत्याख आख इयति यति न नेयति यति न नापापननापा अपरात्स्यामि रात्स्याम्यपापरात्स्यामि रात्स्यामीतीति रात्स्यामि रात्स्यामीति इत्युपावसृजत्युपावसृजतीत्युपावसृजति उपावसृजत्येवमेवमुपावसृजत्युपावसृजत्येवम् उपावसृजतीत्युपा अवसृजति एवमेवैवैवमेवमेव एव तत्तदेवैव तत् तदध्वर्युरध्वर्युस्तत्तदध्वर्युः अध्वर्युराग्रयणमाग्रयणमध्वर्युरध्वर्युराग्रयणम् आग्रयणम् गृहीत्वा गृहीत्वाग्रयणमा आग्रयणम् गृहीत्वा गृहीत्वा यज्ञम् यज्ञम् गृहीत्वा गृहीत्वा यज्ञम् यज्ञमारभ्यारभ्य यज्ञम् यज्ञमारभ्य आरभ्य वाचम् वाचमारभ्यारभ्य वाचम् आरभ्येत्यारभ्य वाचम् विविवाचम् वाचम् वि सृजते सृजते विसृजते सृजते त्रिस्त्रिसृजते सृजते त्रिः त्रिरुहिगुं हिन्त्रिस्त्रिरुहिम् हिं करोति करोति हिगो हिं करोति करोत्युद्गातॄनुद्गातॄन् करोति करोत्युद्गातॄन् गातॄनेवैवोद्गातॄनुद्गातॄनेव गातॄनित्युतो गातॄन् एव तत्तदेवैव तत् वृणीते वृणीते तत्तद्वृणीते वृणीते प्रजापतिः प्रजापतिर्वृणीते वृणीते प्रजापतिः प्रजापतिर्वै वै प्रजापतिः प्रजापतिर्वै प्रजापतिरिति प्रजापतिः वा एष एष वै वा एषः एष यद्यदेष एष यत् आग्रयण आग्रयणो यद्यदा आग्रयणः आग्रयणो यद्यदा आग्रयण आग्रयणो यत् आग्रयणमा आग्रयणं यद्यदा आग्रयणम् आग्रयणम् गृहीत्वा गृहीत्वाग्रयणमाग्रयणम् गृहीत्वा गृहीत्वा हिं करोति हिं करोति गृहीत्वा गृहीत्वा हिं करोति हिं करोति प्रजापतिः प्रजापतिर्हिं करोति हिं करोति प्रजापतिः हिं करोतीति हिं करोति प्रजापतिरेवैव प्रजापतिः प्रजापतिरेव प्रजापतिरिति प्रजापतिः एव तत्तदेवैव तत् प्रजाः प्रजास्तत्तत्प्रजाः प्रजा अभ्यभि प्रजाः प्रजा अभि प्रजा इति प्राजाः अभिजिघ्रति जिघ्रत्यभ्यभिजिघ्रति जिघ्रति तस्मात् तस्मात् जिघ्रति जिघ्रति तस्मात् तस्मात् वत्सं वत्सं तस्मात् तस्मात् वत्सं वत्सं जातं जातं वत्सं वत्सं जातं जातं गौर्गौर्जातं जातं गौः गौरभ्यभिगौर्गौरभि अभिजिघ्रति जिघ्रत्यभ्यभिजिघ्रति जिघ्रत्यात्मात्मा जिघ्रति जिघ्रत्यात्मा आत्मा वै वा आत्मात्मा वै वा एष एष वै वा एषः एष यज्ञस्य यज्ञस्यैष एष यज्ञस्य यज्ञस्य यद्यद्यज्ञस्य यज्ञस्य यत् आग्रयण आग्रयणो यद्यदा आग्रयणः आग्रयणः स। సవనే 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 సవన ఆగ్రయణ ఆగ్రయణ సవనే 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 సవనేభ్యభి సవనే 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 సవనేభి సవనే సవన ఇతి సవనే సవనే అభిగృహ్ణాతి గృహ్ణాత్యభ్యభి గృహ్ణాతి గృహ్ణాత్యాత్మన్నాత్మన్ గృహ్ణాతి గృహ్ణాత్యాత్మన్ ఆత్మన్నేవైవాత్మన్నాత్మన్నేవ ఏవ యజ్ఞం యజ్ఞమేవైవ యజ్ఞం యజ్ఞగోసగోసం యజ్ఞం యజ్ఞగోసం సంతనోతి తనోతి సగం సంతనోతి తనోత్యుపరిష్టాదుపరిష్టాత్తనోతి తనోత్యుపరిష్టాత్ ఉపరిష్టాదోపరిష్టాదుపరిష్టాదా ఆనయతి నయత్యానయతి నయతి రేతో రేతో నయతి నయతి రేతః రేత ఏవైవ రేతో రేత ఏవ ఏవ తత్తదేవైవ తత్ దధాతి దధాతి దత్తదధాతి దధాత్యధస్తాదధస్తాద్దధాతి దధాత్యధస్తాత్ అధస్తాదుపోపాధస్తాదధస్తాదుపా ఉపగృహ్ణాతి గృహ్ణాత్యుపోపగృహ్ణాతి గృహ్ణాతి ప్రప్రగృహ్ణాతి గృహ్ణాతి ప్రా ప్రజనయతి జనయతి ప్రప్రజనయతి జనయత్యేవైవ జనయతి జనయత్యేవ ఏవ తత్తదేవైవ తత్ బ్రహ్మవాదినో బ్రహ్మవాదినస్తత్తద్బ్రహ్మవాదినః బ్రహ్మవాదినో వదంతి వదంతి బ్రహ్మవాదినో బ్రహ్మవాదినో వదంతి బ్రహ్మవాదిన ఇది బ్రహ్మవాదినః వదంతి కస్మాత్ కస్మాత్ వదంతి వదంతి కస్మాత్ కస్మాత్ సత్యాత్ సత్యాత్ కస్మాత్ కస్మాత్ సత్యాత్ సత్యాత్ గాయత్రీ గాయత్రీ సత్యాత్ సత్యాత్ గాయత్రీ గాయత్రీ కనిష్ఠా కనిష్ఠా గాయత్రీ గాయత్రీ కనిష్ఠా కనిష్ఠా ఛందసాం ఛందసాం కనిష్ఠా కనిష్ఠా ఛందసాం ఛందసాగో సతీ సతీ ఛందసాం ఛందసాగో సతీ సతీ సర్వాణి సర్వాణి సతీ సతీ సర్వాణి సర్వాణి సవనాని సవనాని సర్వాణి సర్వాణి సవనాని సవనాని వహతి వహతి సవనాని సవనాని వహతి వహతీతీతి వహతి వహతీతి ఏష ఏష ఇతీత్యేషః ఏష why వా ఏష ఏష why why గాయత్రియై గాయత్రియై why why గాయత్రియై గాయత్రియై వత్సో వత్సో గాయత్రియై గాయత్రియై వత్సః వత్సో యద్యద్ వత్సో వత్సో యత్ యదాగ్రయణ ఆగ్రయణో యద్యదాగ్రయణः ఆగ్రయణస్తంతమా ఆగ్రయణ ఆగ్రయణస్తం తమేవైవ తంతమేవ ఏవ తత్తదేవైవ తత్ తదభినివర్తమభినివర్తం తత్తదభినివర్తం అభినివర్తకో సర్వాణి సర్వాణ్యభినివర్తమభినివర్తకో సర్వాణి అభినివర్తమిత్యభినివర్తం సర్వాణి సవనాని సవనాని సర్వాణి సర్వాణి సవనాని సవనాని వహతి వహతి సవనాని సవనాని వహతి వహతి తస్మాత్ తస్మాత్ వహతి వహతి తస్మాత్ తస్మాత్ వత్సం వత్సం తస్మాత్ తస్మాత్ వత్సం వత్సమపాకృతమపాకృతం వత్సం వత్సమపాకృతం అపాకృతం గౌర్గౌరపాకృతమపాకృతం గౌః అపాకృతమిత్యపా ఆకృతం గౌరభ్యభి గౌర్గౌరభి అభినిన్యా అభ్యభినీ నివర్తతే వర్తతే నినివర్తతే వర్తత ఇతి వర్తతే ఇంద్రో వృత్రాయ వృత్రాయేంద్ర ఇంద్రో వృత్రాయ వృత్రాయ వజ్రం వజ్రం వృత్రాయ వృత్రాయ వజ్రం వజ్రముద్వజ్రం వజ్రముద్ ఉదయచ్చదయచ్చదుదయచ్చద్ యచ్చత్ససో యచ్చదయచ్చత్సః వృత్రో వృత్రः స వృత్రः వృత్రో వజ్రాత్ వజ్రాత్ వృత్రో వృత్రో వజ్రాత్ వజ్రాదుద్యతాదుద్యతాద్ వజ్రాద్ వజ్రాదుద్యతాద్ ఉద్యతాదబిభేద బిభేదుద్యతాదుద్యతాద బిభేద్ ఉద్యతాదిత్యుతో యతాత్ బిభేత్ససో బిభేద బిభేత్సః బ్రవీద బ్రవీత్ ససో బ్రవీత్ బ్రవీన్ మా మా బ్రవీద బ్రవీన్ మా మామే మే మా మామే మే ప్రప్రమే మే ప్ర ప్రహారుహాః ప్రప్రహాః హారస్త్యస్తి హార్ హారస్తి అస్తి why వా అస్త్యస్తి why వా ఇదమిదం why వా ఇదం ఇదం మయి మయీతమిదం మయి మయి వీర్యం వీర్యం మయి మయి వీర్యం వీర్యం తత్తద్ వీర్యం వీర్యం తత్ తత్తే తే తత్తత్తే తే ప్రప్రతే తే ప్రా దాస్యామి దాస్యామి ప్రప్రదాస్యామి దాస్యామీతీతి దాస్యామి దాస్యామీతి ఇతి తస్మై తస్మా ఇతి తస్మై తస్మా ఉఖ్యముఖ్యం తస్మై తస్మా ఉఖ్యం ముఖ్యం ప్రప్రోఖ్య ముఖ్యం ప్రా ప్రాయచ్చదయచ్చత్ ప్రప్రాయచ్చత్ అయచ్చత్ తస్మై తస్మా అయచ్చదయచ్చత్ తస్మై తస్మై ద్వితీయం ద్వితీయం తస్మై తస్మై ద్వితీయం ద్వితీయముదు ద్వితీయం ద్వితీయముత్ ఉదయచ్చదయచ్చదుదయచ్చద్ అయచ్చత్ససో యచ్చదయచ్చత్సః బ్రవీద బ్రవీత్ ససో బ్రవీత్. मामाब्रवीत् ब्रवीन्मामाब्रवीदब्रवीन्मा मे मा मा मे मे प्रप्रमे मे प्रहार्हाः प्रप्रहाः प्रहारस्त्यस्ति हार हारस्ति अस्ति वै वा अस्त्यस्ति वै वा इदमिदं वै वा इदम् इदं मयि मयीदमिदं मयि मयि वीर्यं वीर्यं मयि मयि वीर्यम् वीर्यं तत्तद्वीर्यं वीर्यं तत् तत्ते ते तत्तत्ते ते प्रप्रते ते प्रा दास्यामि दास्यामि प्रप्रदास्यामि दास्यामीतीति दास्यामि दास्यामीति इति तस्मै तस्मा इतीति तस्मै तस्मा उक्थ्यमुक्थ्यं तस्मै तस्मा उक्थ्यम् मुख्यमेवैवोक्थ्यमुख्यमेव एव प्रप्रैवैव प्रा प्रायच्छद यच्छत् प्रप्रायच्छत् अयच्छत् तस्मै तस्मा अयच्छदयच्छत् तस्मै तस्मै तृतीयम् तृतीयम् तस्मै तस्मै तृतीयम् तृतीयमुदु तृतीयम् तृतीयमुदु उदयच्छदयच्छदुदयच्छत् अयच्छत्तम् तमयच्छदयच्छत्तम् तम् विष्णुर्विष्णुस्तम् तम् विष्णुः विष्णुरन्वनु विष्णुर्विष्णुरनु अन्वतिष्ठतातिष्ठतान्वन्वतिष्ठत तिष्ठत जहि जह्यतिष्ठता तिष्ठत जहि जहीतीति जहि जहीति इति स इतीति सः सोऽब्रवीदब्रवीत् स सोऽब्रवीत् ब्रवीन्माब्रवीदब्रवीन्मा मामे मे मा मामे मे प्रप्रमे मे प्रा प्रहार्हाः प्रप्रहाः हारस्यस्ति हार हारस्ति अस्ति वै वा अस्त्यस्ति वै वा इदमिदं वै वा इदम् इदं मयि मयीदमिदं मयि मयि वीर्यं वीर्यं मयि मयि वीर्यम् वीर्यं दत्तद्वीर्यं वीर्यं दत् तत्ते ते तत्तत्ते ते प्रप्रते ते प्रा दास्यामि दास्यामि प्रप्रदास्यामि दास्यामीतीति दास्यामि दास्यामीति इति तस्मै तस्मा इतीति तस्मै तस्मा उक्थ्यमुक्थ्यं तस्मै तस्मा उक्थ्यम् मुख्यमेवैवोख्यमुख्यमेव एव प्रप्रैवैव प्रा प्रायच्छत यच्छत् प्रप्रायच्छत् अयच्छत्तं तमयच्छदयच्छत्तम् तन्निर्मायन् निर्मायन् तन् तन्निर्मायम् निर्मायं भूतं भूतं निर्मायं निर्मायं भूतं निर्मायमिति निः मायम् भूतमहन्नहन् भूतं भूतमहन् अहनु यज्ञो यज्ञो हन्नहनु यज्ञः यज्ञो हि हि यज्ञो यज्ञो हि हितस्य तस्य हि हितस्य तस्य माया माया तस्य तस्य माया मायासीदासीन् माया मायासीत् आसीद्यद्यदासीदासीद्यत् उक्थ्य उक्थ्यो यद्यदुक्थ्यः उक्थ्यो गृह्यते गृह्यत उक्थ्य उक्थ्यो गृह्यते गृह्यत इन्द्रियमिन्द्रियम् गृह्यते गृह्यत इन्द्रियम् इन्द्रियमेवैवेन्द्रियमिन्द्रियमेव एव तत्तदेवैव तत् वीर्यं वीर्यं दत्तद्वीर्यम् वीर्यं यजमानो यजमानो वीर्यं वीर्यं यजमानः यजमानो भ्रातृव्यस्य भ्रातृव्यस्य यजमानो यजमानो भ्रातृव्यस्य भ्रातृव्यस्य वृङ्क्ते वृङ्क्ते भ्रातृव्यस्य भ्रातृव्यस्य वृङ्क्ते वृङ्क्त इन्द्रायेन्द्राय वृङ्क्ते वृङ्क्त इन्द्राय इन्द्राय त्वात्मेन्द्रायेन्द्राय त्वा त्वा बृहद्वते बृहद्वते त्वा त्वा बृहद्वते बृहद्वते वयस्पते वयस्पते बृहद्वते बृहद्वते वयस्पते बृहद्वत इति बृहद्वते वयस्पत इतीति वयस्पते वयस्पत इति याहेतीत्याह हाहेन्द्रायेन्द्राय हाहेन्द्राय इन्द्राय हि हीन्द्रायेन्द्राय हि हि स स हि हि सः सतन्तगोससतम् तं प्रप्रतन्तं प्रा प्रायच्छद यच्छत् प्रप्रायच्छत् अयच्छत् तस्मै तस्मा अयच्छदयच्छत् तस्मै तस्मै त्वा त्वा तस्मै तस्मै त्वा त्वा विष्णवे विष्णवे त्वा त्वा विष्णवे विष्णवे त्वा त्वा विष्णवे विष्णवे त्वा वेदीति त्वा त्वेति याः हेतीत्याह हयद्यदाह हयद् यदेवैव यद्यदेव एव विष्णुर्विष्णुरेवैव विष्णुः विष्णुरन्वतिष्ठतान्वतिष्ठत विष्णुर्विष्णुरन्वतिष्ठत अन्वतिष्ठत जहि जह्यन्वतिष्ठतान्वतिष्ठत जहि अन्वतिष्ठतेत्यनो अतिष्ठत जहीतीति जहि जहीति इति तस्मात् तस्मादितीति तस्मात् तस्मात् विष्णुम् विष्णुम् तस्मात् तस्मात् विष्णुम् विष्णुमन्वा भजत्यन्वा भजति विष्णुम् विष्णुमन्वा भजति अन्वा भजति त्रिस्त्रिरन्वा भजत्यन्वा भजति त्रिः अन्वा भजतीत्यनो आभजति त्रिर्निर्निष्ट्रिस्त्रिर्निः निर्गृह्णाति गृह्णाति निर्निर्गृह्णाति गृह्णाति त्रिस्त्रिर्गृह्णाति गृह्णाति त्रिः। त्रिर्हि त्रिस्त्रिर्हि स हि सः सतन्तगो सतम् तम् तस्मै तस्मै तम् तम् तस्मै तस्मै प्रप्रदस्मै तस्मै प्र प्रायच्छद यच्छत् प्रप्रायच्छत् यच्छदेश एषो यच्छद यच्छदेशः एष ते त एष एष ते तेयो निर्योनिस्ते तेयोनिः योनिः पुनर्हविः पुनर्हविर्योनिर्योनिः पुनर्हविः पुनर्हविरस्यसि पुनर्हविः पुनर्हविरसि पुनर्हविरिति पुनः हविः असीतीत्यस्यसीति इत्याहाहेतीत्याह आह पुनः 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 पुनराहाः पुनः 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 पुनर्हि पुनः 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 पुनर्हि पुनः पुनरिति पुनः पुनः यस्मादस्माद्धिः यस्मात् निर्गृह्णाति निर्गृह्णात्यस्मादस्मान्निर्गृह्णाति निर्गृह्णाति चक्षुश्चक्षुर्निर्गृह्णाति निर्गृह्णाति चक्षुः गृह्णातीति निः गृह्णाति चक्षुर्वै वै चक्षुश्चक्षुर्वै वा एतदेतद्वै वा एतत् एतद्यज्ञस्य यज्ञस्यैतदेतद्यज्ञस्य यज्ञस्य यद्यद्यज्ञस्य यज्ञस्य यत् यदुक्ष उक्ष्यो यद्यदुक्ष्यः उक्थ्यस्तस्मात् तस्मादुक्थ्य उक्थ्यस्तस्मात् तस्मादुक्ष्यमुक्ष्यम् तस्मात् तस्मादुक्ष्यम् उक्थ्यगुं हुतगुं हुतमुक्थ्यमुक्थ्यगुं हुतम् हुतगं सोमाः सोमा हुतगं हुतगं सोमाः सोमा अन्वायन्त्यन्वायन्ति सोमाः सोमा अन्वायन्ति अन्वायन्ति तस्मात् तस्मादन्वायन्त्यन्वायन्ति तस्मात् अन्वायन्तीत्यनो आयन्ति तस्मादात्मात्मा तस्मात् तस्मादात्मा आत्मा चक्षुश्चक्षुरात्मात्मा चक्षुः चक्षुरन्वनु चक्षुश्चक्षुरनु अन्वेत्येत्यन्मन्वेति एति तस्मात् तस्मादेत्येति तस्मात् तस्मादेकमेकम् तस्मात् तस्मादेकम् एकं यन्तं यन्तमेकमेकं यन्तम् यन्तम् बहवो बहवो यन्तम् यन्तम् बहवः बहवोऽन्वनु बहवो बहवो नु अनुयन्ति यन्त्यन्मनुयन्ति यन्ति तस्मात् तस्माद्यन्ति यन्ति तस्मात् तस्मादेक एकस्तस्मात् तस्मादेकः एको बहूनाम् बहूनामेक एको बहूनाम् बहूनाम् भद्रो भद्रो बहूनाम् बहूनाम् भद्रः भद्रो भवति भवति भद्रो भद्रो भवति भवति तस्मात् तस्मात् भवति भवति तस्मात् तस्मादेक एकस्तस्मात् तस्मादेकः एको बह्वीर्बह्वीरेक एको बह्वीः बह्वीर्जाया जाया बह्वीर्बह्वीर्जायाः जाया विन्दते विन्दते जाया जाया विन्दते विन्दते यदि यदि विन्दते विन्दते यदि यदि कामयेत कामयेत यदि यदि कामयेत कामयेताध्वर्युरध्वर्युः कामयेत कामयेताध्वर्युः अध्वर्युरात्मानमात्मानमध्वर्युरध्वर्युरात्मानम् आत्मानं यज्ञयशसेन यज्ञयशसेनात्मानमात्मानं यज्ञयशसेन यज्ञयशसेनार्पयेयमर्पयेयम् यज्ञयशसेन यज्ञयशसेनार्पयेयम् यज्ञयशसेनेति यज्ञा यशसेन अर्पयेयमितीत्यर्पयेयमर्पयेयमिति इत्यन्तरान्तरेतीत्यन्तरा अन्तराहवनीयमाहवनीयमन्तरान्तराहवनीयम् आहवनीयम् च चाहवनीयमाहवनीयम् च आहवनीयमित्याहवनीयम् जहविर्धानगो हविर्धानम् च जहविर्धानम् विर्धानम् च जहविर्धानगो हविर्धानम् च विर्धानमिति हविः धानम् चतिष्ठग्रस्तिष्ठग्रश्च चतिष्ठन् तिष्ठन्न वा वतिष्ठग्गुस्तिष्ठन्न वा अवनयेन्न येदवावनयेत् नयेदात्मानमात्मानम् नयेन्न येदात्मानम् आत्मानमेवैवात्मानमात्मानमेव एव यज्ञयशसेन यज्ञयशसेनैवैव यज्ञयशसेन यज्ञयशसेनार्पयत्यर्पयति यज्ञयशसेन यज्ञयशसेनार्पयति यज्ञयशसेनेति यज्ञा यशसेन अर्पयति यदि यद्यर्पयत्यर्पयति यदि यदि कामयेत कामयेत यदि यदि कामयेत कामयेत यजमानं यजमानं कामयेत कामयेत यजमानम् यजमानं यज्ञयशसेन यज्ञयशसेन यजमानं यजमानं यज्ञयशसेन यज्ञयशसेनार्पयेयमर्पयेयं यज्ञयशसेन यज्ञयशसेनार्पयेयम् यज्ञयशसेनेति यज्ञा यशसेन अर्पयेयमितीत्यर्पयेयमर्पयेयमिति इत्यन्तरान्तरेतीत्यन्तरा अन्तरासदोहविर्धाने सदोहविर्धाने अन्तरान्तरासदोहविर्धाने सदोहविर्धाने तिष्ठग्गुस्तिष्ठन्। सदो हविर्धाने सदो हविर्धाने तिष्ठन् सदो हविर्धाने इति सदः हविर्धाने तिष्ठन्न वा तिष्ठग्गुस्तिष्ठन्न वा वनयेन्न एतवावनयेत् यजमानं यजमानं नयेन्न येद्यजमानम् यजमानमेवैव यजमानं यजमानमेव एव यज्ञयशसेन यज्ञयशसेनैवैव यज्ञयशसेन यज्ञयशसेनार्पयत्यर्पयति यज्ञयशसेन यज्ञयशसेनार्पयति यज्ञयशसेनेति यज्ञा यशसेन अर्पयति यदि यद्यर्पयत्यर्पयति यदि यदि कामयेत कामयेत यदि यदि कामयेत कामयेत सदस्यान् सदस्यान् कामयेत कामयेत सदस्यान् सदस्यान् यज्ञयशसेन यज्ञयशसेन सदस्यान् सदस्यान् यज्ञयशसेन यज्ञयशसेनार्पयेयमर्पयेयं यज्ञयशसेन यज्ञयशसेनार्पयेयम् यज्ञयशसेनेति यज्ञा यशसेन अर्पयेयमितीत्यर्पयेयमर्पयेयमिति इति सदः सद इतीति सदः सद आलभ्यालभ्य सदः सद आलभ्य आलभ्या वा बालभ्यालभ्या वा आलभ्येत्यालभ्य अवनयेन्न येत वावनयेत् नयेत् सदस्यान् सदस्यान् नयेन्नयेत् सदस्यान् सदस्यानेवैव सदस्यान् सदस्यानेव एव यज्ञयशसेन यज्ञयशसेनैवैव यज्ञयशसेन यज्ञयशसेनार्पयत्यर्पयति यज्ञयशसेन यज्ञयशसेनार्पयति यज्ञयशसेनेति यज्ञा यशसेन अर्पयतीत्यर्पयति आयुर्वै वा आयुरायुर्वै वा एतदेतद्वै वा एतत् एतद्यज्ञस्य यज्ञस्यैतदेतद्यज्ञस्य यज्ञस्य यद्यद्यज्ञस्य यज्ञस्य यत् ध्रुवो ध्रुवो यद्यद्ध्रुवः ध्रुव उत्तम उत्तमो ध्रुवो ध्रुव उत्तमः उत्तमो ग्रहाणाम् ग्रहाणामुत्तम उत्तमो ग्रहाणाम् तम इत्युतोत्तमः ग्रहाणाम् गृह्यते गृह्यते ग्रहाणाम् ग्रहाणाम् गृह्यते गृह्यते तस्मात् तस्मात् गृह्यते गृह्यते तस्मात् तस्मादायुरायुष्टस्मात् तस्मादायुः आयुः प्राणानाम् प्राणानामायुरायुः प्राणानाम् प्राणानामुत्तममुत्तमम् प्राणानाम् प्राणानामुत्तमम् प्राणानामिति प्राणानाम् उत्तमम् मूर्धानम् मूर्धानमुत्तममुत्तमम् मूर्धानम् उत्तममित्युत्तमम् मूर्धानम् दिवो दिवो मूर्धानम् मूर्धानम् दिवः दिवो अरतिमरतिम् दिवो दिवो अरतिम् अरतिम् पृथिव्याः पृथिव्या अरतिमरतिम् पृथिव्याः पृथिव्या इतीति पृथिव्याः पृथिव्या इति हेतीत्याह मूर्धानम् मूर्धानमाहाह मूर्धानम् मूर्धानमेवैव मूर्धानम् मूर्धानमेव एवैनमेनमेवैवैनम् मेनगुं समानानागुं समानानामेनमेनगुं समानाना समानानाम् करोति करोति समानानागुं समानानाम् करोति करोति वैश्वानरम् वैश्वानरम् करोति करोति वैश्वानरम् वैश्वानरमृतायर्ताय वैश्वानरम् वैश्वानरमृताय मृताय जातम् जातमृतायर्ताय जातम् जातमग्निमग्निम् जातम् जातमग्निम् अग्निमितीत्यग्निमग्निमिति इत्याहाहेतीत्याह आह वैश्वानरम् वैश्वानरमाहाह वैश्वानरम् वैश्वानरगुं हि वैश्वानरम् वैश्वानरगुं हि देवतया देवतया हि देवतया देवतयायुरायुर्देवतया देवतयायुः आयुर्भयतो वैश्वानर उभयतो वैश्वानर आयुरायुर्भयतो वैश्वानरः उभयतो वैश्वानरो गृह्यते गृह्यत उभयतो वैश्वानर उभयतो वैश्वानरो गृह्यते भयतो वैश्वानर इत्युभयतः वैश्वानरः गृह्यते तस्मात् तस्मात् गृह्यते गृह्यते तस्मात् तस्मादुभयत उभयतस्तस्मात् तस्मादुभयतः उभयतः प्राणाः प्राणा उभयत उभयतः प्राणाः प्राणा अधस्तादधस्तात् प्राणाः प्राणा अधस्तात् प्राणा इति प्राणाः अधस्ताच्च चाधस्तादधस्ताच्च चोपरिष्टादुपरिष्टाच्च चोपरिष्टात् उपरिष्टाच्च चोपरिष्टादुपरिष्टाच्च चार्थिनोऽर्थिनश्च चार्थिनः अर्थिनोऽन्येऽन्येऽर्थिनोऽर्थिनोऽन्ये अन्ये ग्रहा ग्रहा अन्येऽन्ये ग्रहाः ग्रहा गृह्यन्ते गृह्यन्ते ग्रहा ग्रहा गृह्यन्ते। गृह्यन्तेऽर्ध्यर्थी गृह्यन्ते गृह्यन्तेऽर्थी अर्धी ध्रुवो ध्रुवोऽध्यर्थी ध्रुवः तस्मात् तस्मात् ध्रुवो ध्रुवस्तस्मात् तस्मादध्यर्थी तस्मात् तस्मादर्थी अध्यवाङ्गवाङ्गध्यर्थ्यवाङ्गो वाङ् प्राणः प्राणो वाङ्गवाङ् प्राणः प्राणोऽन्येषामन्येषाम् प्राणः प्राणोऽन्येषाम् प्राण इति प्राणः अन्येषाम् प्राणानाम् प्राणानामन्येषामन्येषाम् प्राणानाम् प्राणानामुपोप्त उपोप्ते प्राणानाम् प्राणानामुपोप्ते प्राणानामिति प्राणानाम् उपोप्तेऽन्येऽन्य उपोप्त उपोप्तेऽन्ये उपोप्त इत्युपा उक्ते अन्ये ग्रहा ग्रहा अन्येऽन्ये ग्रहाः ग्रहाः साध्यन्ते साध्यन्ते ग्रहा ग्रहाः साध्यन्ते साध्यन्तेऽनुपोप्तेऽनुपोप्ते साध्यन्ते साध्यन्तेऽनुपोप्ते अनुपोप्ते ध्रुवो ध्रुवोऽनुपोप्तेऽनुपोप्ते ध्रुवः अनुपोप्त इत्यनुपा उक्ते ध्रुवस्तस्मात् तस्मात् ध्रुवो ध्रुवस्तस्मात् तस्मादस्थास्थातस्मात् तस्मादस्थ्ना अस्नान्या अन्या अस्थ्नास्थ्नान्याः अन्याः प्रजाः प्रजा अन्या अन्याः प्रजाः प्रजाः प्रतितिष्ठन्ति प्रतितिष्ठन्ति प्रजाः प्रजाः प्रतितिष्ठन्ति प्रजा इति प्राजाः प्रतितिष्ठन्ति मागुंसेन मागुंसेन प्रतितिष्ठन्ति प्रतितिष्ठन्ति मागुंसेन प्रतितिष्ठन्तीति प्रतितिष्ठन्ति मागुंसेनान्या अन्या मागुंसेन मागुंसेनान्याः अन्या असुरा असुरा अन्या अन्या असुराः असुरा वै वा असुरा असुरा वै वा उत्तरत उत्तरतो वै वा उत्तरतः उत्तरतः पृथिवीम् पृथिवीमुत्तरत उत्तरतः पृथिवीम् उत्तरत इत्युत्तरतः पृथिवीम् पर्याचिकीर्षन् पर्याचिकीर्षन् पृथिवीम् पृथिवीम् पर्याचिकीर्षन् पर्याचिकीर्षन्ताम् ताम् पर्याचिकीर्षन् पर्याचिकीर्षन्ताम् पर्याचिकीर्षन्निति परि आचिकीर्षन् तान् देवा देवास्तान् तान् देवाः देवा ध्रुवेण ध्रुवेण देवा देवा ध्रुवेण ध्रुवेणादृगुंहन् दृगुंहन् ध्रुवेण ध्रुवेणादृगुंहन् अदृगुंहन् तत्तदृगुंहन् अदृगुंहन् तत् ध्रुवस्य ध्रुवस्य तत्तद्ध्रुवस्य ध्रुवस्य ध्रुवत्वम् ध्रुवत्वम् ध्रुवस्य ध्रुवस्य ध्रुवत्वम् ध्रुवत्वं यद्यद्ध्रुवत्वं ध्रुवत्वं यत् ध्रुवत्वमिति ध्रुवात्वम् यद्ध्रुवो ध्रुवो यद्यद्ध्रुवः ध्रुव उत्तरत उत्तरतो ध्रुवो ध्रुव उत्तरतः उत्तरतः साध्यते साध्यत उत्तरत उत्तरतः साध्यते उत्तरत इत्युतोत्तरतः साध्यते धृत्यै धृत्यै साध्यते साध्यते धृत्यै धृत्या आयुरायुर्धृत्यै धृत्या आयुः आयुर्वै वा आयुरायुर्वै वा एतदेतद्वै वा एतत् एतद्यज्ञस्य यज्ञस्यैतदेतद्यज्ञस्य यज्ञस्य यद्यद्यज्ञस्य यज्ञस्य यत् ध्रुवो ध्रुवो यद्यद्ध्रुवः ध्रुव आत्मात्मा ध्रुवो ध्रुव आत्मा आत्मा होता होतात्मात्मा होता होता यद्यद्धोता होता यत् होतृजमसे होतृजमसे यद्यद्धोतृजमसे होतृजमसे ध्रुवम् ध्रुवगो होतृजमसे होतृजमसे ध्रुवम् होतृचमस इति होतृचमसे ध्रुवमवनयत्यवनयति ध्रुवम् ध्रुवमवनयति वनयत्यात्मन्नात्मन्न वनयत्य वनयत्यात्मन् वनयतीत्यवनयति आत्मन्नेवैवात्मन्नात्मन्नेव एव यज्ञस्य यज्ञस्यैवैव यज्ञस्य यज्ञस्यायुरायुर्यज्ञस्य यज्ञस्यायुः आयुर्दधाति दधात्यायुरायुर्दधाति दधाति पुरस्तात् पुरस्तात् दधाति दधाति पुरस्तात् पुरस्तादुक्थस्योक्थस्य पुरस्तात् पुरस्तादुक्थस्य उक्थस्यावनीयो वनीय उक्थस्योक्थस्यावनीयः वनीय इतीत्यवनीयो। इत्याहुरोपनीय इति अवनीय इत्यवानीयः। इत्याहुराहुरितीत्याहुः। आहुः पुरस्तात् पुरस्तादाहुराहुः पुरस्तात्। पुरस्ताद्धिः पुरस्तात् पुरस्ताद्धि। आयुष आयुषो हि ह्यायुषः। आयुषो भुङ्क्ते भुङ्क्त आयुष आयुषो भुङ्क्ते। भुङ्क्ते मध्यतो मध्यतो भुङ्क्ते भुङ्क्ते मध्यतः। मध्यतोपनीयोपनीयो मध्यतो मध्यतोपनीयः। अवनीय इतीत्यवनीयो वनीय इति। अवनीय इत्यवानीयः। इत्याहुराहुरितीत्याहुः। आहुर्मध्यमेन मध्यमेनाहुराहुर्मध्यमेन। मध्यमेन हि मध्यमेन मध्यमेन हि। यायुष आयुषो हि ह्यायुषः। आयुषो भुङ्क्ते भुङ्क्त आयुष आयुषो भुङ्क्ते। भुङ्क्त उत्तरार्ध उत्तरार्धे भुङ्क्ते भुङ्क्त उत्तरार्धे। उत्तरार्धे वनीयो वनीय उत्तरार्ध उत्तरार्धे वनीयः। उत्तरार्ध इत्युत्तरा अर्धे। वनीय इतीत्यवनीयो वनीय इति। अवनीय इत्यवानीयः। इत्याहुराहुरितीत्याहुः। आहुरुत्तमेनोत्तमेनाहुराहुरुत्तमेन। उत्तमेन हि ह्युत्तमेनोत्तमेन हि। उत्तमेनेत्युत्तमेन। आयुष आयुषो हि ह्यायुषः। आयुषो भुङ्क्ते भुङ्क्त आयुष आयुषो भुङ्क्ते। भुङ्क्ते वैश्वदेव्यां वैश्वदेव्यां भुङ्क्ते भुङ्क्ते वैश्वदेव्यां। वैश्वदेव्यामृचिरुचि वैश्वदेव्यां वैश्वदेव्यामृचि। वैश्वदेव्यामिति वैश्वदेव्यां। शस्यमानायागो शस्यमानायामृचिरुचि शस्यमानाया। शस्यमानायामवाव शस्यमानायागो शस्यमानायामवा। अवनयति नयत्यवावनयति। नयति वैश्वदेव्यो वैश्वदेव्यो नयति नयति वैश्वदेव्यः। वैश्वदेव्यो वै वै वैश्वदेव्यो वैश्वदेव्यो वै। वैश्वदेव्य इति वैश्वदेव्यः। वै प्रजाः प्रजा वै वै प्रजाः। प्रजाः प्रजासु प्रजासु प्रजाः प्रजाः प्रजासु। प्रजा इति प्राजाः। प्रजास्वेवैव प्रजासु प्रजास्वेव। प्रजास्मिति प्राजासु। एवायुरायुरेवैवायुः। आयुर्दधाति दधात्यायुरायुर्दधाति। दधातीति दधाति। यज्ञेन वै वै यज्ञेन यज्ञेन वै। वै देवा देवा वै वै देवाः। देवाः सुवर्गगो सुवर्गम् देवा देवाः सुवर्गम्। सुवर्गम् लोकम् लोकगो सुवर्गगो सुवर्गम् लोकम्। सुवर्गमिति सुवहागम्। लोकमायन्नायन् लोकम् लोकमायन्। आयन्ते त आयन्नायन्ते। मन्यन्त मन्यन्त ते ते मन्यन्त। मन्यन्त मनुष्या मनुष्या मन्यन्त मन्यन्त मनुष्याः। मनुष्या नो मनुष्या मनुष्याणः। नोन्वा भविष्यन्त्यन्वा भविष्यन्ति नो नोन्वा भविष्यन्ति। अन्वा भविष्यन्तीत्यन्वा भविष्यन्त्यन्वा भविष्यन्तीति। अन्वा भविष्यन्तीत्यनु आभविष्यन्ति। ते त इति ते। ते संवत्सरेण संवत्सरेण ते ते संवत्सरेण। संवत्सरेण योपयित्वा योपयित्वा संवत्सरेण संवत्सरेण योपयित्वा। संवत्सरेणेति संवत्सरेण। योपयित्वा सुवर्गगो सुवर्गं योपयित्वा योपयित्वा सुवर्गम्। सुवर्गं लोकं लोकगो सुवर्गगो सुवर्गं लोकम्। स्वर्गमिति सुवहागम्। लोकमायन्नायन् लोकं लोकमायन्। आयन्तम् तमायन्नायन्तम्। तमृषय ऋषयस्तं तमृषयः। ऋतुग्रहैरऋतुग्रहैरऋषय ऋषय ऋतुग्रहैः। ऋतुग्रहैरेवैवर्तुग्रहैरऋतुग्रहैरेव। ऋतुग्रहैरित्युतुग्रहैः। एवान् वन्दे वैवानो। अनुप्रप्राण्वनुप्रा। प्राजानन्न जानन् प्रप्राजानन्। जानन् यद्यदजानन्न जानन् यत्। यदृतुग्रहा ऋतुग्रहा यद्यदृतुग्रहाः। ऋतुग्रहा गृह्यन्ते गृह्यन्त ऋतुग्रहा ऋतुग्रहा गृह्यन्ते। ऋतुग्रहा इत्यृतुग्रहाः। गृह्यन्ते सुवर्गस्य सुवर्गस्य गृह्यन्ते गृह्यन्ते सुवर्गस्य। सुवर्गस्य लोकस्य लोकस्य सुवर्गस्य सुवर्गस्य लोकस्य। सुवर्गस्येति सुवहागस्य। लोकस्य प्रज्ञात्यै प्रज्ञात्यै लोकस्य लोकस्य प्रज्ञात्यै। प्रज्ञात्यै द्वादश द्वादश प्रज्ञात्यै प्रज्ञात्यै द्वादश। प्रज्ञात्या इति प्राज्ञात्यै। द्वादश गृह्यन्ते गृह्यन्ते द्वादश द्वादश गृह्यन्ते। गृह्यन्ते द्वादश द्वादश गृह्यन्ते गृह्यन्ते द्वादश। द्वादश मासा मासा द्वादश द्वादश मासाः। मासाः संवत्सरः संवत्सरो मासा मासा। संवत्सरः। संवत्सरः संवत्सरस्य संवत्सरस्य संवत्सरः संवत्सरः संवत्सरस्य संवत्सर इति संवत्सरः। संवत्सरस्य प्रज्ञात्यै प्रज्ञात्यै संवत्सरस्य संवत्सरस्य प्रज्ञात्यै संवत्सरस्येति संवत्सरस्य प्रज्ञात्यै सह सह प्रज्ञात्यै प्रज्ञात्यै सह प्रज्ञात्या इति प्राज्ञात्यै। सह प्रथमौ प्रथमौ सह सह प्रथमौ प्रथमौ गृह्येते गृह्येते प्रथमौ प्रथमौ गृह्येते। गृह्येते सह सह गृह्येते गृह्येते सह गृह्येते इति गृह्येते। सहोत्तमावुत्तमौ सह सहोत्तमौ। उत्तमौ तस्मात् तस्मादुत्तमावुत्तमौ तस्मात् तमाविद्युत्तमौ। तस्मात् द्वौ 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 तस्मात् तस्मात् द्वौ द्वौ। द्वौ द्वा ऋतू ऋतू द्वौ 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 द्वा ऋतू। द्वौ द्वाविति द्वौ द्वौ। ऋतू उभयतो मुखमुभयतो मुखमृतू ऋतू उभयतो मुखम्। ऋतु इत्युतु। उभयतो मुखमृदुपात्रमृदुपात्रमुभयतो मुखमुभयतो मुखमृदुपात्रम्। उभयतो मुखमित्युभयतः मुखम्। ऋतुपात्रम् भवति भवत्युतुपात्रमृदुपात्रम् भवति। ऋतुपात्रमित्युतु पात्रम्। भवति कः को भवति भवति कः। को हि कः को हि। तद्धिः तत्। तद्वेद वेद तत्तद्वेद। वेद यतो यतो वेद वेद यतः। ऋतूनामृतूनां यतो यत ऋतूनाम्। ऋतूनाम् मुखम् मुखमृतूनाम् ऋतूनाम् मुखम्। मुखमृतुनर्तुना मुखम् मुखमृतुना। ऋतुना प्रप्रार्तुनर्तुना प्र प्रेष्ये एष्य प्रप्रेष्य। ष्येतीष्येष्येति। इति षट् षडिति षट्। कृत्वः कृत्वः षट् षट् कृत्वः। आहाः कृत्वः कृत्व आहा। आह षट् षडाः षट्। षट् वै वै षट् षट् वै। ऋतव ऋतवो वै वा ऋतवः। ऋतव ऋतून् ऋतून् ऋतव ऋतव ऋतून्। ऋतूनेवैवर्तो ऋतूनेव। एव प्रीणाति प्रीणात्येवैव प्रीणाति। प्रीणात्युतुभिर्ऋतुभिः प्रीणाति प्रीणात्युतुभिः। ऋतुभिरितीत्यृतुभिर्ऋतुभिरिति। ऋतुभिरित्युतुभिः। इति चतुश्चतुरितीति चतुः। चतुश्चतुष्पदश्चतुष्पदश्चतुश्चतुश्चतुष्पदः। चतुष्पद एवैव चतुष्पदश्चतुष्पद एव। चतुष्पद इति चतुः पदः। एव पशून् पशूनेवैव पशून्। पशून् प्रीणाति प्रीणाति पशून् पशून् प्रीणाति। प्रीणाति द्विर्द्विः प्रीणाति प्रीणाति द्विः। पुनः पुनर्द्विर्द्विः पुनः। पुनर्ऋतुनर्तुना पुनः पुनर्ऋतुना। पुनः हर्तुनर्तुनाः। आह तस्पदो द्विपद आहाह द्विपदः। द्विपद एवैव द्विपदो द्विपद एव। द्विपद इति द्विपदः। एव प्रीणाति प्रीणात्येवैव प्रीणाति। प्रीणात्युतुनर्तुना प्रीणाति प्रीणात्युतुना। ऋतुना प्रप्रार्तुनर्तुना प्र। प्रेष्ये एष्य प्रप्रेष्य। ष्येतीष्येष्येति। इति षट् षडितीति षट्। षट् कृत्वः कृत्वः षट् षट् कृत्वः। कृत्व आहाह कृत्वः कृत्व आहा। हर्तुभिर्ऋतुभिराह हर्तुभिः। ऋतुभिरिति ऋतुभिर्ऋतुभिरिति। ऋतुभिरित्युतुभिः। इति चतुश्चतुरितीति चतुः। चतुस्तस्मात् तस्मात् चतुश्चतुस्तस्मात्। तस्मात् चतुष्पादश्चतुष्पादस्तस्मात् तस्मात् चतुष्पादः। चतुष्पादः पशवः पशवश्चतुष्पादश्चतुष्पादः पशवः। चतुष्पाद इति चतुः पादः। पशव ऋतून् ऋतून् पशवः पशव ऋतून्। ऋतूनुपार्तून् ऋतूनुपा। उपजीवन्ति जीवन्त्युपोपजीवन्ति। जीवन्ति द्विर्द्विर्जीवन्ति जीवन्ति द्विः। पुनः पुनर्द्विर्द्विः पुनः। पुनर्ऋतुनर्तुना पुनः पुनर्ऋतुना। ऋतुनाः हर्तुनर्तुनाः। आह तस्मात् तस्मादाह तस्मात्। तस्मात् द्विपादो द्विपादस्तस्मात् तस्मात् द्विपादः। द्विपादश्चतुष्पदश्चतुष्पदो द्विपादो द्विपादश्चतुष्पदः। द्विपाद इति द्विपादः। चतुष्पदः पशून् पशूगुश्चतुष्पदश्चतुष्पदः पशून्। चतुष्पद इति चतुः पदः। पशूनुपोप पशून् पशूनुपा। जीवन्ति जीवन्त्युपोपजीवन्ति। जीवन्त्युतुनर्तुना जीवन्ति जीवन्त्युतुना। ऋतुना प्रप्रार्तुनर्तुना प्र। प्रेष्ये एष्य प्रप्रेष्य। ष्येतीष्येष्येति। इति षट् षडितीति षट्। कृत्वः कृत्वः षट् षट् कृत्वः। कृत्व आहाह कृत्वः कृत्व आहा। हर्तुभिर्ऋतुभिराह हर्तुभिः ऋतुभिरिति ऋतुभिर्ऋतुभिरिति ऋतुभिरित्युतुभिः इति चतुश्चतुरितीति चतुः चतुर्द्विर्द्विश्चतुश्चतुर्द्विः पुनः पुनर्द्विर्द्विः पुनः पुनर्ऋतुनर्तुना पुनः पुनर्ऋतुना ऋतुनाः हर्तुनर्तुनाः आहाक्रमणमाक्रमणमाहाक्रमणम् आक्रमणमेवैवाक्रमणमाक्रमणमेव आक्रमणमित्याक्रमणम् एव तत्तदेवैव तत् सेतुगो सेतुम् तत्तत्सेतुम् सेतुं यजमानो यजमानः सेतुगो सेतुं यजमानः यजमानः कुरुते कुरुते यजमानो यजमानः कुरुते कुरुते सुवर्गस्य सुवर्गस्य कुरुते कुरुते सुवर्गस्य वर्गस्य लोकस्य लोकस्य सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्यै समष्ट्यै लोकस्य लोकस्य समष्ट्यै समश्चैन न समश्चै समश्चैन समष्ट्या इति सम् अष्ट्यै नान्यो अन्यो न नान्यः अन्योन्यमन्यमन्योन्योन्यम् अन्यमन्वन्वन्यमन्यमनो अनुप्रप्राणमनुप्रा प्रपद्येत पद्येत प्रप्रपद्येत पद्येत यद्यत्पद्येत पद्येत यत् यदन्यो अन्यो यद्यदन्यः अन्योन्यमन्यमन्योन्योन्यम् अन्यमनुप्रपद्येतानुप्रपद्येतान्यमन्यमनुप्रपद्येत प्रपद्येतर्तुरुरुतुरनुप्रपद्येतानुप्रपद्येतर्तुः प्रपद्येतेत्यनो प्रपद्येत ऋतुरुऋतुमृतुमृतुरुऋतुम् ऋतुमन्वन् ऋतुमृतुमनो अनुप्रप्राण्वनुप्रा पद्येत पद्येत प्रप्रपद्येत पद्येतर्तव ऋतवः पद्येत पद्येतर्तवः ऋतवो मोहुका मोहुका ऋतव ऋतवो मोहुकाः मोहुका स्युस्युर्मोहुका मोहुका स्युः स्युः प्रसिद्धम् प्रसिद्ध गुस्युः स्युः प्रसिद्धम् प्रसिद्धमेवैव प्रसिद्धम् प्रसिद्धमेव प्रसिद्धमिति प्रासिद्धम् एवाध्वर्युरध्वर्युरेवैवाध्वर्युः ध्वर्युर्दक्षिणेन दक्षिणेनाध्वर्युरध्वर्युर्दक्षिणेन दक्षिणेन प्रप्रदक्षिणेन दक्षिणेन प्रपद्यते पद्यते प्रप्रपद्यते पद्यते प्रसिद्धम् प्रसिद्धम् पद्यते पद्यते प्रसिद्धम् प्रसिद्धम् प्रतिप्रस्थाता प्रतिप्रस्थाता प्रसिद्धम् प्रसिद्धम् प्रतिप्रस्थाता प्रसिद्धमिति प्रासिद्धम् प्रतिप्रस्थातोत्तरेणोत्तरेण प्रतिप्रस्थाता प्रतिप्रस्थातोत्तरेण प्रस्थातेति प्रति प्रस्थाता उत्तरेण तस्मात् तस्मादुत्तरेणोत्तरेण तस्मात् उत्तरेणेत्युत्तरेण तस्मादादित्य आदित्यस्तस्मात् तस्मादादित्यः आदित्यः षट् षडादित्य आदित्यः षट् षण्मासो मासः षट् षण्मासः मासो दक्षिणेन दक्षिणेन मासो मासो दक्षिणेन दक्षिणेनैत्येति दक्षिणेन दक्षिणेनैति एति षट् षडेत्येति षट् षडुत्तरेणोत्तरेण षट् षडुत्तरेण उत्तरेणोपयाम गृहीत उपयाम गृहीत उत्तरेणोत्तरेणोपयाम गृहीतः उत्तरेणेत्युत्तरेण उपयाम गृहीतोऽस्यस्युपयाम गृहीत उपयाम गृहीतोऽसि उपयाम गृहीत इत्युपयामा गृहीतः सगो सर्पः सगो सर्पोऽस्यसि सगो सर्पः सगो सर्पोऽस्यसि सगो सर्पः सगो सर्पोऽसि सगो सर्प इति सं सर्पः अस्य गुंहस्पत्याया गुंहस्पत्यायास्यस्य गुंहस्पत्याया गुंहस्पत्याय त्वा त्वा गुंहस्पत्याय गुंहस्पत्याय त्वा गुंहस्पत्यायेत्य गुंहः पत्याया त्वेतीति त्वा त्वेति इत्याहेतीत्याह आहास्त्यस्त्याहास्ति अस्ति त्रयोदशस्त्रयोदशोऽस्त्यस्ति त्रयोदशः त्रयोदशो मासो मासस्त्रयोदशस्त्रयोदशो मासः त्रयोदश इति त्रयः दशः मास इतीति मासो मास इति इत्याहुराहुरितीत्याहुः आहुस्तन्तमाहुराहुस्तम् तमेवैव तन्तमेव एव तत्तदेवैव तत् प्रीणाति प्रीणाति तत्तत् प्रीणाति प्रीणातीति प्रीणाति हरिर्भिर्यदतो न ऊनमाप्यायय हरिभो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अध ते स्याम ब्रह्म प्रावादिष्मतन्नो माहासीत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्. नमो वेङ्कटेशाय. नमो.